श्री गणेशाय नमः। श्री सरस्वत्यै नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर् गुरुर्देवो महेश्वर गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरुवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरुवे नमः। ब्रह्मस्तुति। निराकार मीडेथ साकार मीडे गुणाधार तो निर्गुणाधार मीडे। निराकार मीडेथ साकार मीडे गुणाधार तो निर्गुणाधार मीडे। सदा सर्जनं पालनं नाशनं च निरीहोऽपि लीला इतं यो विधत्ते। जगद्व्यापकं सच्चिदानन्दरूपं तमीशं जगज्जीवनाधारमीडे। निराकारमीडेथ साकारमीडे गुणाधार तो निर्गुणाधारमीडे। सदा योगिनस्तन्मनस्कास्तुवन्तः कृपालेशतो यस्य तत्त्वं भजन्ति। सुकर्तुं न कर्तुं तथा कर्तुमन्यत् समर्थं बलेः सम्प्रतिहारमीडे। निराकारमीडेथ साकारमीडे गुणाधार तो निर्गुणाधारमीडे। वृथापीदमानन्दधामत्वमेति प्रभो केवलं तद् दयाभाजनाय। अकामोक्तिनामार्चनेन प्रसन्नं मुनिसार संसार संसारमीडे। निराकारमीडेथ साकारमीडे गुणाधार तो निर्गुणाधारमीडे। विकारो न यस्मिन् प्रकारो न यस्य विरागानुरागौ न कुत्रापि यस्य। तथापि हलीला विधाप्तावतारं जगत्शिक्षमाणं परमपारमीडे। निराकारमीडेथ साकारमीडे गुणाधार तो निर्गुणाधारमीडे। सरस्वती वंदना। ऐ देवी सरस्वती मातस्त्वं मयि देहि दयां दयनीयतमे। ऐ देवी सरस्वती मातस्त्वं मयि देहि दयां दयनीयतमे। हे भारति भारत देशमिमं कुरुकान्ततमं कमनीयतमे। भवती भवतीह सदा सदया निजदास जने महनीयतमे। करुणावती मयि च करो तु कृपां सरले सरले भवदीयतमे। कृतवत्यसि जननि बहून् सुकवीन् भवभूतिमुखान् भवपूज्यतमे। कृपया कुरु मामपि शक्तियुतं सुकविं कविवृन्द सुवन्द्यतमे। हासीदति सन्तम से पतितं रहितं भगवत्या कष्टतमे। ननु संस्कृतवाणी पुनर्दयतां भवती निज भारत इष्टतमे। ऐ देवी सरस्वती मातस्त्वं मयि देहि दयां दयनीयतमे अयि देवि सरस्वति मातस्त्वं मयि देहि दयां दयनीयतमे। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। शम ओम। जय माँ।